अभिवादे अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। सर्वादौ प्रमुखाः वार्ताः। महाराष्ट्र झारखण्ड राज्ययोः कस्य भवेत् नूतनप्रशासनं? विधानसभा निर्वाचनानां परिणामः घोषयिष्यते अद्य। प्रातः 8 वादनात् आरभते मतगणना। उत्तर प्रदेश, मध्य प्रदेश, बिहार राज्यानि समेत्य 14 राज्यानां 48 विधानसभासनेषु उपनिर्वाचनानां परिणामः अद्य। वायनाड, नांदेड लोकसभासनयोः अपि अद्य निर्णयदिवसः। उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः अद्य प्रयागराज यात्रां कुर्यात्। जनवरी मासात् आयोजयिष्यमाणस्य महाकुम्भपर्वणः सज्जतानां कुर्यात् समीक्षाम्। संयुक्त राज्य अमेरिका देशे डोनाल्ड ट्रम्प इत्यस्य शासनकाले स्कॉट बेसेंट इत्यसौ भवितुं शक्यः कोषसचिवः। कर विनियमन परिष्कारयोः पक्षधरः अस्ति बेसेंट इत्येषः। पर्थ निकषस्पर्धायाः अद्य द्वितीयदिवसः। ऑस्ट्रेलिया दलं 7 स्तोभहानिपुरस्सरं 83 धावनाङ्कैः पृष्ठे। प्रथमपाल्यां भारतेन अर्जिताः 85 धावनाङ्काः। अथ वार्ताः विस्तृतीकृताः। झारखण्ड राज्ये निर्वाचने कः विजयी भवेत्? यत्र एकतः राष्ट्रीय जनतांत्रिक संयुतिः झारखण्डे स्वविजयं काङ्क्षते, तत्रैव शासनरतस्य झारखण्ड मुक्ति मोर्चा इत्येतस्य दलस्य नेतृत्वे विद्यमाना संयुतिः राज्ये विजयार्थम् आश्वस्तमस्ति। वस्तुतः न केवलं दलानि अपितु सर्वेपि जनाः निर्वाचनपरिणामं ज्ञातुं तत्पराः सन्ति। कतिपयकालानन्तरमेव मतगणना समारब्धा भवेत्। तदनन्तरं प्रायः झारखण्ड निर्वाचनपरिणामः यथाक्रमं सर्वसमक्षम् आगच्छेत्। मतगणना केन्द्रेषु दृढा सुरक्षा व्यवस्था कृता अस्ति। प्रातः 8 वादनतः मतानां गणनाकार्यं समारब्धं भवेत्। सर्वप्रथमं पोस्टल बैलेट इत्येतस्य, तदनन्तरं च ईवीएम यन्त्रस्थानां मतानां गणना समारब्धा स्यात्। मतगणना क्षेत्रशः करिष्यते। संख्यादृशा तोरपा इत्यत्र सर्वतः न्यूनेषु 17 चक्रेषु अथ चतरा इत्यत्र सर्वाधिकेषु 27 चक्रेषु मतगणना भवेत्। ज्ञातमेव यत् झारखण्ड विधानसभा निर्वाचनं 2 चरणयोः आयोजितमासीत्। प्रथमचरणपरं मतदानं नवंबर मासस्य 13 दिनाङ्के अथ द्वितीयचरणे मतदानं 20 दिनाङ्के आयोजितमासीत्। निर्वाचनायोगेन सर्वासु 81 विधानसभासनेषु शान्तिपूर्णरीत्या मतगणनायै व्यापकप्रबन्धाः कृताः सन्ति। महाराष्ट्रराज्ये कः विजयम् अवाप्नुयात् इति अद्य एव स्पष्टं भवेत्। प्रायः एकमासात् प्रवर्तमानस्य निर्वाचनसङ्घर्षस्य अद्य परिणामदिनमस्ति। 37,140 प्रत्याशिनां भाग्यनिर्णयः अद्य एव भवेत्। प्रातः 8 वादनतः मतगणनायाः आरम्भः अस्ति। ततः शनैः परिणामाः सर्वैरपि ज्ञास्यन्ते। मतगणनाम् आलक्ष्य निर्वाचनायोगेन सर्वव्यवस्थाः पूर्णाः कृताः सन्ति। मतगणनाकेन्द्रेषु अपि सुदृढा सुरक्षा व्यवस्था अस्ति। महाराष्ट्रे विधानसभायाम् आहत्य 88,200 आसनानि सन्ति। विजयार्थं च 45,100 आसनानि अपेक्षितानि भवेयुः। वस्तुतः एतस्मिन् सन्दर्भे सर्वेषां मनस्सु एकः एव प्रश्नः अस्ति यत् कः भविष्यति निर्वाचनविजेता इति। प्रधानमन्त्री नरेन्द्र मोदी गतरात्रौ नाइजीरिया, ब्राजील, गयाना इति देशत्रयस्य सफलां यात्रां कृत्वा स्वदेशं प्रत्यागतः। स्वीययात्रावधौ प्रधानमन्त्री विविधसम्मेलनेषु उपवेशनेषु च सहभागितां कृतवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः साहित्योत्सवस्य साहित्य आज तक नामाख्ये 7th संस्करणे मुख्यातिथिरूपेण भागं गृह्णीयात्। राष्ट्रपतिः इंडिया टुडे ग्रुप इत्येतद्वारा आयोजिते कार्यक्रमे आज तक साहित्य जागृति सम्माननमिति पुरस्कारानपि वितरणं कुर्यात्।
अवधेयं यत् राजधान्यां दिल्ल्यां मेजर ध्यानचंद राष्ट्रीय क्रीडाङ्गणे अयं त्रिदिवसीय कार्यक्रमः नवंबर मासस्य चतुर्विंशति दिनाङ्कपर्यन्तम् आयोजितं भविष्यति। प्रयागराजे महाकुंभयोजनपराः सज्जताः तीव्रगत्या प्रवर्तमानाः सन्ति। मेलकप्राधिकरणद्वारा संगमस्थले आयोक्ष्यमाणाय मेलकाय 400 हेक्टेयर्मितं स्थानं निश्चितमस्ति। मेलकाधिकारी विवेकः चतुर्वेदी संसूचितवान् यत् 19-द्विसहस्रतमवर्षस्य अपेक्षया ऐषमः आयोक्ष्यमाणे कुम्भमेलके सार्धैकगुणितानां श्रद्धालूनाम् आगमनस्य संभावनास्ति। एतत् सर्वमपि आकलय्य प्रशासनद्वारा मेलकक्षेत्रे आपणादिसम्बद्धाः वाससम्बद्धाः च व्यवस्थाः दिसम्बर मासस्य 15 दिनाङ्कं यावत् पूरयिष्यन्ते। इस बार महाकुंभ 2025 को व्यवस्था की दृष्टि से करीब 4000 हेक्टेयर में ये मेला फैला हुआ है और करीब 25 सेक्टरों में विभक्त किया गया है। बसावट का कार्य हम लोगों ने शुरू कर दिया है और टारगेट है कि हम लोग 15 दिसंबर के आसपास मेला बसा लेंगे। हम लोग 1.5 से 2 गुना ज़्यादा श्रद्धालुओं की उम्मीद कर रहे हैं। बिजली, पानी, जो भी आधारभूत सुविधाएं हैं उनका व्यवस्थापन, सारी चीज़ों का व्यवस्थापन और वहाँ पर साफ सफाई इत्यादि मेंटेन कराना, समस्त सेक्टर में जितने भी कार्य मेला प्राधिकरण द्वारा हैं वो सब एक सेक्टर मजिस्ट्रेट द्वारा इंश्योर किए जाएंगे। जनवरी मासे आयोक्ष्यमाणाय महाकुंभाय उत्तरप्रदेश प्रशासनं सर्वथा सक्रियमस्ति। अद्य मुख्यमंत्री योगी आदित्यनाथः स्वयमपि प्रयागराज प्रवासं कुर्यात्, यत्र असौ महाकुम्भसम्बद्धाः विविधाः सज्जताः समीक्षेत। अनतिचिरमेव योगी मन्त्रिमण्डलेन महाकुम्भस्य सज्जताव्यवस्थापराः 23 प्रस्तावाः स्वीकृताः आसन्। भारतीय जनता पार्टी दलस्य शुक्रवासरे नवदिल्ल्याम् एकं महत्त्वपूर्णोपवेशनम् आकारितम्। भाजपदलस्य राष्ट्रीय अध्यक्षस्य JP नड्डा इत्यस्य अध्यक्षतायां दलस्य राज्याध्यक्षाः संघटनमन्त्रिणः च एतस्मिन् उपवेशने भागं गृहीतवन्तः। अत्र हि संघटनसम्बद्धविषयेषु चर्चा अभवत्। दलं मण्डलीयं, जनपदस्तरीयम् अथ च राज्यस्तरीयं संघटननिर्वाचनं कुर्यात्। एतेषां निर्वाचनानां समाप्तेः अनन्तरं भाजपादलं स्वीयं नूतनं राष्ट्रीय अध्यक्षं घोषयिष्यति। आगामी वर्षस्य जनवरी मासपर्यन्तं भाजपादलस्य नूतन राष्ट्रीय अध्यक्षस्य घोषणा भवेत्। देशस्य राजधान्यां नवदिल्ल्याम् अथ समीपस्थेषु क्षेत्रेषु च वायुप्रदूषणस्तरः सततम् अतिनिकृष्टस्थित्यामस्ति। एतद्विषये शीर्षन्यायालये वादश्रवणं जातं, यत्र शीर्षन्यायालयेन दिल्लीप्रशासनं भृशं तर्जितम्। दिल्लीप्रशासनेन श्रेणीकृतप्रतिक्रियापरकार्याचरणयोजनायाः 4थः स्तरः प्रवर्तितः आसीत्, परं तस्य क्रियान्वयनेन न्यायालयः सन्तुष्टः नास्ति। न्यायालयेन उक्तं यत् दिल्ल्यां भारवाहियानानां प्रवेशरोधाय प्रशासनेन यथा कार्याचरणम् उद्घोषितं तेन कोऽपि सन्तुष्टः नास्ति। न्यायालयेन एतस्मिन्नेव प्रसङ्गे पृष्टं यत् दिल्ल्यां प्रायः शताधिकानि प्रवेशस्थानानि सन्ति, यत्र कथमपि प्रवेशदृष्ट्या सुरक्षापृच्छादि व्यवस्था नास्ति। शीर्षन्यायालयेन इतदपि संसूचितं यत् 13 संख्याकैः अधिवक्तृभिः स्वेच्छया न्यायालययुक्तत्वेन स्वीकृतिः प्रदत्ता। एते अधिवक्तारः दिल्ल्यां विभिन्नेषु प्रवेशस्थानेषु निरीक्षणदायित्वं निर्वक्ष्यन्ति अथ वस्तुस्थितिं विज्ञापयिष्यन्तीति। राजधान्यां दिल्ल्यां राष्ट्रीय राजधानी क्षेत्रे च वायुप्रदूषणस्थितिः भयावहा अस्ति। राजधान्यां दिल्ल्यां राष्ट्रीय राजधानी क्षेत्रे च वायुगुणवत्तायाः क्षीणतायाः प्रतिक्रियारूपेण ग्रैप इत्यस्य 4थः चरणः नवंबर मासस्य 18 दिनाङ्कतः प्रवृत्तः। सर्वसम्भवप्रयत्नानान्तरं प्रदूषणम् अधुनापि दुःस्थितौ एव अस्ति। दिल्ली पर्यावरणमन्त्री गोपाल रायः प्रदूषणनियन्त्रणार्थं कार्यान्वयनम् अवलोकयितुं नरेला सिन्धुसीम्नि निरीक्षणं कृतवान्। निरीक्षणकाले पर्यावरणमन्त्री उक्तवान् यत् दिल्ल्यां प्रदूषणस्तरं न्यूनीकर्तुम् अस्माकं प्रशासनम् अनारतं कार्यं कुर्वदस्ति। ग्रैप 4 इत्यस्य कार्यान्वयनेन प्रदूषकवाहनानां प्रवेशः प्रतिबन्धितः अपि अस्ति। दिल्ली में जितने वाहन हैं जो प्रदूषण फैलाते हैं उनको ग्रैप 4 के तहत जो है एंट्री बैन है। जो दिल्ली में CNG इलेक्ट्रिक
की जो गाड़ियां हैं, ट्रक्स हैं, BS6 की हैं, उनको एंट्री है। आज कई जगह से ये कंप्लेंट आ रही थी कि बॉर्डर्स पे बिना चेक किए ही गाड़ियों की एंट्री मिल रही है। तो आज हम यहाँ पर नरेला बॉर्डर पे देखने के लिए आए हैं। मैं सभी लोगों से यही अपील करना चाहता हूँ कि चाहे वो ड्राइवर्स हों, ट्रक ओनर्स हों, कि दिल्ली के अंदर प्रदूषण की रोकथाम के लिए गाड़ियों पे अभी एंट्री बैन है। इसलिए इस तरह की गाड़ियाँ ना भेजें, जिससे कि दिल्ली के अंदर जो प्रदूषण का स्तर है उसमें कमी लाई जा सके। संयुक्त राज्य अमेरिका देशे नवनिर्वाचितः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ उक्तवान् यत् तेन प्रमुखनिवेशकः स्कॉट बेसेंट इत्येषः कोषसचिवरूपेण चितः। कोषसचिवस्य पदम् आर्थिकनियामक अन्ताराष्ट्रियप्रकरणेषु व्यापकप्रभावयुतं प्रमुखं केन्द्रीयमन्त्रिमण्डलीयपदमस्ति। अवधेयं यत् स्कॉट बेसेंट इत्यसौ कर विनियमनपरिष्कारयोः पक्षधरः अपि अस्ति। पर्थ निकषस्पर्धायाः अद्य द्वितीयः दिवसः अस्ति। ऑस्ट्रेलियादलं 7 स्तोभानि पुरस्सरं 63 धावनाङ्कैः पृष्ठतः अस्ति। प्रथमपाल्यां भारतेन तावत् 50 धावनाङ्काः अर्जिताः। द्वितीयदिवसे स्पर्धा पर्थनगरस्य ऑप्टस् क्रीडाङ्गणे प्रातः 10:15 समारभेत। अद्य तावत् भारतीयं दलम् ऑस्ट्रेलियादलं शीघ्रातिशीघ्रं परास्तं कर्तुं क्रीडेत्। प्रियवीक्षकाः, वार्तावल्याः च समीक्षकाः, अत्र भवतः सर्वान् संस्कृतानुरागिजनान् वयं सविनयं स्मारयामः यत् वार्तावल्याः नवाङ्कम् अद्य पूर्वतः विनिर्धारिते काले अर्थात् सायं 6:30 भवन्तः द्रष्टुं शक्नुवन्ति। एतस्य च पुनः प्रसारणं रविवासरे प्रातः 7:30 भविष्यति। संस्कृत जो है ये हमारा संस्कृति है। संस्कृत का बहुत ज़्यादा प्रसार होना चाहिए, जिसमें वार्तावली भी उपादान है। वैश्विको गुरुरयं भवतु नो भारतं संस्कृतेन संस्कृतम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।